श्रीमद् वाग्भट विरचितम् अष्टाङ्गहृदयं सूत्रस्थानं प्रथम आयुष्कामेयम् अध्यायः। श्लोकः संसर्गसन्निपातश्च तद्वितृक्षयकोपतः समासः सम्यक् सृञ्जति इति संसर्ग सम्यक् निश्चयेन पद्यते इति सन्निपातः द्वौ च त्रयश्च द्वित्रियाः शयश्च कोपश्च शयकोपाः तेषु द्वित्रीणां क्षयकोपः तस्मात् द्वौ च त्रयश्च क्षयश्च कोपश्च संधि सन्निपातः प्लस च विसर्ग संधि अंतर्लिंग विभक्ति वचनानि संसर्ग अकारांत पुल्लिंग प्रथम विभक्ति एकवचनम् सन्निपातः अकारांत पुल्लिंग प्रथम विभक्ति एकवचन च अव्यया प्रत्ययः कोपतः कोपत प्लस तसिल्ल प्रत्यय द्वित्रिक्षय कोपतः द्वित्रिक्षय कोपत प्लस तसिल्ल प्रत्यय पदार्थ सन्निपातः बॉन्डिंग ऑफ थ्री दोषा क्षय डिक्रीज प्रकोप aggravated संसर्ग bonding of two doshas च and अन्वयः द्वौ त्रिक्षय कोपतः तत् संसर्ग सन्निपातः च भवति अर्थ when two of these doshas are vitiated in unison either in kshaya that is decrease from or prakopa that is aggravated from the condition is called as samsarga pathological bondage of two doshas and when all the three doshas are vitiated in tutum the condition is called sannipata that is pathological bandage of all three doshas. धन्यवादः।